मित्राणि नमस्कारः। नवमी कक्षायाः मणिका इति पाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं सप्तमपाठस्य द्वितीयं भागं पठिष्यामः। अधुना पञ्चमं सुभाषितं पठामः। अस्मिन् सुभाषिते चन्दनवृक्षस्य अङ्गानां महत्त्वं वर्णितम् अस्ति। मूलं भुजङ्गैः, शिखरं प्लवङ्गैः, शाखाविहङ्गैः, कुसुमानि भृङ्गैः, नास्त्येव तच्चन्दनपादपस्य यन्नाश्रितं सत्त्वभरैः समन्तात्। श्लोकस्य पदविभागः। मूलं भुजङ्गैः, शिखरं प्लवङ्गैः, शाखा विहङ्गैः, कुसुमानि भृङ्गैः, न अस्ति एव तत् चन्दनपादपस्य यत् न आश्रितं सत्त्वभरैः समन्तात्। अधुना सुभाषितस्य अन्वयं पश्यामः। चन्दनपादपस्य मूलं भुजङ्गैः, शिखरं प्लवङ्गैः, शाखा विहङ्गैः, कुसुमानि भृङ्गैः युक्तानि भवन्ति। तत् अङ्गं न अस्ति एव यत् सत्त्वभरैः समन्तात् आश्रितं न स्यात्। अधुना शब्दार्थान् जानीमः। चन्दनपादपस्य इत्युक्ते चन्दनवृक्षस्य, मूलम् इत्युक्ते वृक्षस्य जडम्, आङ्ग्ले रूट्, भुजङ्गैः इत्युक्ते सर्पैः इति, शिखरम् इत्युक्ते वृक्षस्य ऊर्ध्वभागः, हिन्द्यां पेड्का उपरि भाग इति, प्लवङ्गैः इत्युक्ते वानरैः, शाखा इत्युक्ते हिन्द्यां टह्नी अथवा डाल् इति, आङ्ग्ले च ब्राञ्च् आफ् द ट्री, विहङ्गैः इत्युक्ते पक्षिभिः इति, कुसुमानि इत्युक्ते पुष्पाणि इति। कुसुम इति अकारान्तनपुंसकलिङ्गशब्दस्य प्रथमाविभक्तेः बहुवचने कुसुमानि इति भवति। भृङ्गैः इत्युक्ते भ्रमरैः, हिन्द्यां भौरोंसे, नास्त्येव अर्थात् नहि है। सत्त्वभरैः इत्युक्ते प्राणिसमूहैः अथवा प्राणिभिः। समन्तात् इत्युक्ते सम्पूर्णरूपेण, हिन्द्यां पूरी तरह से। यन्नाश्रितम् इत्युक्ते सहारा न लिया हुआ इति भवति। अधुना प्रश्नोत्तराणि ज्ञास्यामः। चन्दनपादपस्य मूलं भुजङ्गैः, शिखरं प्लवङ्गैः, शाखा विहङ्गैः, कुसुमानि भृङ्गैः युक्तानि भवन्ति। कस्य वृक्षस्य मूलं भुजङ्गैः युक्तं भवति? चन्दनवृक्षस्य मूलं भुजङ्गैः युक्तं भवति। चन्दनवृक्षस्य कुसुमानि कैः युक्तानि भवन्ति? चन्दनवृक्षस्य कुसुमानि भृङ्गैः युक्तानि भवन्ति। चन्दनवृक्षस्य मूलं कैः युक्तं भवति? चन्दनवृक्षस्य मूलं भुजङ्गैः युक्तं भवति। चन्दनवृक्षस्य शिखरं कैः युक्तं भवति? चन्दनवृक्षस्य शिखरं प्लवङ्गैः युक्तं भवति। चन्दनवृक्षस्य शाखा कैः युक्तं भवति? चन्दनवृक्षस्य शाखा विहङ्गैः युक्तं भवति। चन्दनपादपस्य तत् अङ्गं नास्ति एव यत् सत्त्वभरैः समन्तात् आश्रितं न स्यात्। अर्थात् चन्दनपादपस्य सर्वाणि अङ्गानि पूर्णरूपेण प्राणिसमूहैः आश्रितं भवन्ति।
कस्य समन्तात् सत्त्वभरैः आश्रितं भवति? चन्दनपादपस्य समन्तात् सत्त्वभरैः आश्रितं भवति। सत्त्वभरैः किम् आश्रितं भवति? सत्त्वभरैः चन्दनपादपस्य प्रत्येकम् अङ्गम् आश्रितं भवति। सुभाषितस्य भावार्थः: चन्दनवृक्षस्य मूलं सर्पैः, शिखरं वानरैः, शाखा पक्षिभिः, पुष्पाणि च भ्रमरैः युक्तानि भवन्ति। चन्दनपादपस्य एकमपि अङ्गं तादृशं न अस्ति यत् प्राणिसमूहैः आश्रितं न। अर्थात् चन्दनवृक्षस्य सर्वाणि अङ्गानि पूर्णरूपेण प्राणिभिः आश्रितानि भवन्ति। हिन्द्यां भावार्थः: चन्दनवृक्ष की जड़ सांपों से, शिखर बंदरों से, शाखाएं पक्षियों से, फूल भंवरों से युक्त होते हैं। चंदन वृक्ष का एक भी अंग वैसा नहीं है जो प्राणियों से आश्रित ना हो। चंदन पेड़ के सभी अंग पूर्ण रूप से प्राणियों के आश्रय हेतु होते हैं। अधुना आंग्लार्थं पश्यामः। The root of sandalwood trees are occupied by snakes, upper part by monkeys, branches by birds, and the flowers by bees. Like this, no part of the sandalwood tree is left unoccupied or unutilized by the living beings. अधुना निम्बवृक्षस्य विषये एकं सुभाषितं पठामः। निम्ब त्वदीयकटुता यदि दाहहन्त्री, गायन्तु मूढमनुजास्तव दोषगाथाः। तप्तास्त एव तपनोपमपित्ततापैः, गास्यन्ति मित्रवर तावकगीतकानि। अधुना सुभाषितस्य पदविभागं कुर्मः। निम्ब त्वदीयकटुता यदि दाहहन्त्री, गायन्तु मूढमनुजाः तव दोषगाथाः। तप्ताः ते एव तपनोपमपित्ततापैः, गास्यन्ति मित्रवर तावकगीतकानि। अधुना सुभाषितस्य अन्वयं पश्यामः। हे निम्ब, त्वदीयकटुता यदि दाहहन्त्री अस्ति तर्हि मूढमनुजाः तव दोषगाथाः गायन्तु। हे मित्रवरा निम्ब, ये तपनोपमपित्ततापैः तप्ताः जनाः सन्ति ते तावकगीतकानि एव गास्यन्ति। निम्ब इति अकारान्तपुल्लिङ्गशब्दस्य सम्बोधनप्रथमाविभक्तौ हे निम्ब इति भवति। त्वदीयकटुता इत्युक्ते तव तिक्तता, निम्बवृक्षस्य कटुता इत्यर्थः। यदि इति अव्ययम्। यदि इत्यनेन सह तर्हि इत्यस्य प्रयोगः भवति। दाहहन्त्री इत्युक्ते पित्तताप निवारिका, हिन्द्यां पित्तताप को दूर करने वाली। मूढमनुजाः इत्युक्ते मूर्खजनाः, अर्थात् ये निम्बवृक्षस्य विशेषतां न जानन्ति ते। दोषगाथाः इत्युक्ते दोषानां गाथाः इति। गायन्तु इत्यत्र गै धातुः लोट्लकारः प्रथमपुरुषः बहुवचनम् अस्ति। तप्तास्ते, तप्ताः ते। तप्ताः अर्थात् सूर्यतापेन पीडिताः। तपनोपमपित्ततापैः इत्यत्र पदत्रयम् अस्ति। तपनः, उपमा, पित्ततापैः। तपनः अर्थात् सूर्यः। द्वितीयं पदम् उपमा इति अस्ति। अस्य अर्थः सदृशः
इति। अन्तिमं च पदं पित्ततापैः इति। अस्य अर्थः पित्तस्य तापैः इति। इत्युक्ते सूर्यसदृशतीव्रपित्तदोषैः। हिन्द्यां सूर्य के समान तपाने वाले पित्त की गर्मी से। गास्यन्ति इत्युक्ते गानं करिष्यन्ति। गास्यन्ति इत्यत्र गै धातुः, दृट्लकारः, प्रथमपुरुषः, बहुवचनं च अस्ति। तावक गीतकानि इत्युक्ते तव गीतानि। अधुना प्रश्नोत्तराणि पश्यामः। के गायन्तु? मूढमनुजाः गायन्तु। मूढमनुजाः किं गायन्तु? मूढमनुजाः दोषगाथाः गायन्तु। तव इत्युक्ते कस्य? तव इत्युक्ते निम्बस्य। मूढमनुजाः कस्य दोषगाथाः गायन्तु? मूढमनुजाः निम्बस्य दोषगाथाः गायन्तु। त्वदीयकटुता इति पदे त्वदीय इति कस्य कृते प्रयुक्तम्? त्वदीयकटुता इति पदे त्वदीय इति निम्बस्य कृते प्रयुक्तम्। निम्बस्य कटुता कीदृशी अस्ति? निम्बस्य कटुता दाहहन्त्री अस्ति। जनाः कैः तप्ताः सन्ति? जनाः तपनोपमपित्ततापैः तप्ताः सन्ति। के गास्यन्ति? ये जनाः सूर्यसदृशतीव्रपित्तदोषैः पीडिताः सन्ति। ते किं गास्यन्ति? ते गीतकानि गास्यन्ति। ते कस्य गीतकानि गास्यन्ति? ते निम्बवृक्षस्य गीतकानि गास्यन्ति। मित्रवरा इति सम्बोधनं पदं कस्य कृते प्रयुक्तम्? मित्रवरा इति सम्बोधनं पदं निम्बवृक्षस्य कृते प्रयुक्तम्। तावक इति पदं कस्य कृते प्रयुक्तम्? तावक इति पदं निम्बवृक्षस्य कृते प्रयुक्तम्। अधुना सुभाषितस्य भावार्थं पश्यामः। हे निम्ब, तव कटुता पित्ततापनिवारिका अस्ति। तथापि मूर्खजनाः तव दोषगाथाः गायन्ति। हे मित्रवरा, ये जनाः सूर्यसदृशतापेन पित्तेन पीडिताः सन्ति, ते तु तव गीतानि एव गास्यन्ति, अर्थात् तव प्रशंसां कुर्वन्ति। सुभाषितस्य हिन्द्यर्थः। हे नीम के पेट, तुम्हारी कटुता पित्त के ताप को शांत करने वाली है, तथापि मूर्ख लोग तुम्हारी दोषगाथा गाते हैं। हे मित्रवरा, जो लोग सूर्य की गर्मी के समान तपाने वाले पित्त के ताप से संतप्त हैं, वे तो तुम्हारा गुणगान करेंगे। अधुना आंग्लार्थं पश्यामः। O neem tree, let the foolish people blame your bitterness, which actually removes the affliction due to bile. But those distressed due to bile, which is similar to the heat of the sun, having got cured from that distress, sing songs in your praise. अधुना अग्रिमं सुभाषितं पठामः। धत्ते भरं कुसुमपत्रफलावलीनां घर्मव्यथां वहति शीतभवां रुजञ्च। यो सर्वमर्पयति चान्यसुखस्य हेतोः, तस्मै वदान्यगुरवे तरवे नमोऽस्तु। अधुना सुभाषितस्य पदविभागं पश्यामः। धत्ते भरं कुसुमपत्रफल आवलीनां घर्मव्यथां वहति शीतभवां रुजन् च यः सर्वं समर्पयति च अन्यसुखस्य हेतोः, तस्मै वदान्यगुरवे
तरवे नमः अस्तु। अधुना सुभाषितस्य अन्वयं पश्यामः। कुसुमपत्रफल आवलीनां भारं धत्ते, शीतभवां ऋजं घर्मव्यथां च वहति। अन्यसुखस्य हेतोः यः सर्वम् अर्पयति तस्मै वदान्यगुरवे तरवे नमः अस्तु। आदौ शब्दार्थान् पश्यामः। अवलीनाम् इत्युक्ते समूहानां, भरम् अर्थात् भारं, धत्ते इत्युक्ते धारणं करोति। धत्ते इत्यत्र धा इति आत्मनेपदिधातुः, लट्लकारः, प्रथमपुरुषः, एकवचनम्। शीतभवाम् इत्युक्ते शीतकारणात् उत्पन्नाम्, रुजम् अर्थात् कष्टम्, घर्मव्यथाम् अर्थात् आतपस्य व्यथाम् अथवा गर्मी के कष्ट को। च इति अव्ययपदम्। वहति इत्यत्र वह धातुः, लट्लकारः, प्रथमपुरुषः, एकवचनम् अस्ति। चान्यसुखस्य च अन्य सुखस्य अर्थात अन्य के सुख के लिए, फॉर अदर्स हैप्पीनेस। हेतोः, हेतु इति शब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति। कारणात् इत्यर्थः। यो, यत् इति सर्वनामशब्दस्य प्रथमा विभक्तेः एकवचने भवति। जो इति अस्य अर्थः। सर्वमर्पयति, सर्वम् अर्पयति। अर्पयति अर्थात् अर्पणं करोति। तस्मै इति पदं तत् इति सर्वनामशब्दस्य चतुर्थी विभक्तेः एकवचने भवति। वदान्यगुरवे, वदान्य अर्थात् श्रेष्ठ, गुरवे अर्थात् गुरु के लिए। तरवे इत्यत्र तरु इति उकारान्तशब्दः चतुर्थी विभक्तिः एकवचनम् अस्ति। वृक्ष के लिए इति अस्य हिंदी अर्थः। नमोस्तु, नमः अस्तु। अस्तु इत्यत्र अस् धातुः, लोट्लकारः, प्रथमपुरुषः, एकवचनम् अस्ति। वृक्षाय नमः इत्यर्थः भवति। आङ्ग्ले सल्यूट ऑफ ट्री। अधुना प्रश्नोत्तराणि पश्यामः। किं धत्ते? भरं धत्ते। केषां भरं धत्ते? कुसुमपत्रफलावलीनां भरं धत्ते। किं वहति? रुजं घर्मव्यथां च वहति। केषां रुजं घर्मव्यथां च वहति? शीतभवां रुजं घर्मव्यथां च वहति। किं समर्पयति? सर्वं समर्पयति। कस्मात् हेतोः सः सर्वं समर्पयति? अन्यसुखस्य हेतोः सः सर्वं समर्पयति। कस्मै नमः अस्तु? तरवे नमः अस्तु। कीदृशाय तरवे नमः अस्तु? वदान्यगुरवे तरवे नमः अस्तु। वदान्यगुरवे इत्यत्र चतुर्थी विभक्तेः एकवचनम् अस्ति। वदान्यगुरवे अर्थात् उदारेषु श्रेष्ठाय। यः उदारेषु श्रेष्ठः अस्ति तस्मै नमः अस्तु। अधुना अस्य भावार्थं पश्यामः। यः वृक्षः पुष्पाणां, पत्राणां, फलानां च भारस्य धारणं करोति, शीतकारणात् उत्पन्नां रुजम् अर्थात् पीडां, घर्मस्य व्यथां च वहति, अन्येषां सुखस्य कृते सर्वम् अर्पयति, तादृशाय उदारेषु श्रेष्ठाय वृक्षाय प्रणामः भवतु। सुभाषितस्य हिन्द्यर्थः। वृक्ष फूलों, पत्रों तथा फलों की आवलियों का भार सहन करते हुए उनका पोषण भी करते हैं।
शीत और ऊष्मा से उत्पन्न दुख और क्लेशों को सहन करते हुए अपना सब कुछ दूसरों के सुख के लिए अर्पित करते हैं, ऐसे उदार श्रेष्ठ वृक्ष को प्रणाम हो। अधुना आंग्लार्थं पश्यामः। The trees bear bunches of flowers, leaves, and fruits. They withstand the heat of the sun and give shadow to others, and tolerate the effect of cold themselves. Let us salute the great teacher, the tree, who provides everything for others' happiness. एतावता अस्माभिः सप्तमपाठस्य द्वितीयः भागः पठितः। अग्रिमपाठे पुनः मिलामः। धन्यवादः।